नमः सर्वेभ्यः सर्वाभ्यश्च। कक्षायाः प्रारम्भे अद्य अपि ध्येयमन्त्रस्य उच्चारणं करिष्यति अनन्या भगिनी। सर्वेभ्यो नमो नमः। ध्येयमन्त्रः। पठामि संस्कृतं नित्यं, वदामि संस्कृतं सदा, ध्यायामि संस्कृतं सम्यक्, वन्दे संस्कृतमातरम्। संस्कृतस्य प्रसाराय नैदं सर्वं ददाम्यहं, संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम्। संस्कृतस्य कृते जीवन्, संस्कृतस्य कृते यजन्, आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम्। वन्दे संस्कृतमातरम्। धन्यवाद। वयं सर्वे जानीमः अद्य अस्माकं शिक्षापाठ्यक्रमस्य 10मदिनम् अस्ति। अद्य अपि अस्माकं कक्षायां शिक्षकत्वेन अस्ति संस्कृतभारत्याः पूर्णकालिककार्यकर्तारः श्रीमान् विक्रम विश्वास महोदय। वयं प्रथमदिने तु महोदयेन सह परिचिताः स्मः, अतः अहं महोदयं निवेदयामि कृपया अद्यतनकक्षा स्वीकरोतु इति। धन्यवादाः। समेषां स्वागतमस्ति। तो एतावत्पर्यन्तं वयं शिक्षा इति पाठ्यक्रमस्य इत्युक्ते पत्राचारद्वारा संस्कृतम् इति पाठयोजनायाः शिक्षा इति पाठ्यक्रमस्य पाठं पठन्तः स्मः। एतावत्पर्यन्तं कृदन्तप्रत्ययाः एते याः सन्ति तान् प्रत्ययान् वयं ज्ञातवन्तः। कृदन्तरूपाणि वयं ज्ञातवन्तः, तस्य व्यवहारः कथं, प्रयोगः कथं, तेन वाक्यनिर्माणं कथं कर्तव्यम् इत्यादि नैकाः विषयाः वयम् अस्माभिः ज्ञाताः। अद्य एकं नूतनं विषयं वयं पठामः। नूतनविषयः यथा एकमहं वाक्यं सूचयामि, वाक्यं वदामि। अहं विद्यालयं गच्छामि। अहं विद्यालयं गच्छामि इति वाक्यमस्ति। तत्र इति समयः इति सूच्यते चेत् कदा इति प्रश्नः भवति। कदा विद्यालयं गच्छामि इति मम माता यदि प्रश्नं पृच्छति यत् भवान् कदा विद्यालयं गमिष्यति इति प्रश्नः अस्ति चेत् तर्हि मया समयः वक्तव्यः, अमुकसमये अहं विद्यालयं गमिष्यामि इति सामान्यतया तस्य वाक्यस्य रूपं तथा भवति। परन्तु अस्य प्रश्नस्य इत्युक्ते विद्यालयं कदा गमिष्यति इति अस्य प्रश्नस्य उत्तरं भिन्नक्रमेण अपि वक्तुं शक्यते। यथा यदा मम मित्रम् आगच्छति तदा अहं विद्यालयं गच्छामि। मम मित्रं यदा आगच्छति, मम मित्रं मम गृहम् आगमिष्यति, तेन सह अहं विद्यालयं गच्छामि इत्यादि अस्ति। अर्थात् यदा मम मित्रम् आगमिष्यति तस्मिन् काले एव अहं विद्यालयं गमिष्यामि, तस्मात् पूर्वं न गच्छामि। तत्रैव एषः एव विषयः यः अस्ति, तस्य विषयस्य वयं सत्सप्तमी इति नाम्ना अपि वयं ज्ञातुं शक्ष्यामः। सत्सप्तमी इति अस्य प्रयोगं कृत्वा अपि वयम् एतस्य उत्तरं, प्रश्नस्य उत्तरं दातुं शक्ष्यामः। यथा मम मित्रम् आगच्छति सति अहं विद्यालयं गच्छामि। मम मित्रम् आगच्छति सति अहं विद्यालयं गच्छामि इति अस्ति। तत्र अस्माकं यः पाठः अस्ति, पुस्तकम् अस्ति, शिक्षा इति पुस्तकं, तत्र
रविः कदा गच्छति, रविः कदा आगच्छति इति प्रश्नः। रविः एकः बालकः, सः वदति पिता आगच्छति सति अहम् आगच्छामि, अर्थात यदा पिता आगमिष्यति तस्मिन् काले अहम् आगमिष्यामि इति अस्ति। यस्मिन् काले पिता आगमिष्यति तस्मिन् काले अहम् आगमिष्यामि इत्युक्ते तद् सत् सप्तमी इति प्रयोगं कुर्मश्चेत् अत्र पिता आगच्छति सति अहं विद्यालयम् अहम् आगच्छामि। रविः वदति पिता आगच्छति सति अहं विद्यालयं गच्छामि। अयमेव विषयः, अद्यतनविषयः तथा अस्ति। सत् सप्तमी इति विषयः अस्ति। अहं स्क्रीन् शेर् करोमि, स्क्रीन् शेर् कृत्वा दर्शयामि एकक्षणम्। अस्माकं पाठः अस्ति, स्क्रीन् शेर् इति करणीयं भवति, तत् एकक्षणम्। स्क्रीन् दृश्यते खलु? आं महोदय। अत्र नवमः पाठः इति अस्ति। अस्मिन् नवमे पाठे सर्वादौ उपरि एकं वाक्यं, भवन्तः सर्वदा पश्यन्ति, एकं वाक्यं सदा पाठस्य प्रारम्भे, नूतनपाठस्य प्रारम्भे सदा एकं वाक्यं निश्चयेन दीयते। तस्य अर्थः अपि बङ्गभाषया तस्य अर्थः अपि भवति। अत्र अस्ति अव्यवस्थितचित्तस्य प्रसादोऽपि भयङ्करः। अव्यवस्थितचित्तस्य प्रसादो अपि भयङ्करः इत्युक्ते यस्य चित्तं, मनः वा चित्तं अव्यवस्थितम् अस्ति, इत्युक्ते यस्य मनसि व्यवस्थितरूपेण किमपि नास्ति, यदा कदा सः यत्किमपि मनसि आगच्छति तस्मिन् समये तदेव करोति, तस्य निश्चितं किमपि नास्ति। इत्युक्ते युवावस्थायाम् अस्माकं संस्कृतभारत्या ज्येष्ठः कार्यकर्ता एकं वाक्यं वदति स्म। युवावस्थायां कथं दशा भवति, वदति न माँ का डर न बाप का डर, बेटा निकला वॉलंटियर इति एकं वाक्यम्। अहमपि सदा वदामि एतद् वाक्यं, भवन्तः अपि श्रुतवन्तः स्युः। अर्थात् तस्य कस्यापि डर् भयं नास्ति, सः यत्किमपि करोति तस्य व्यवस्थितं किमपि नास्ति। यदा निद्रां करोति, यदा कदा उत्तिष्ठति, यदा भोजनं करोति, यदा भ्रमणं करोति इत्यादि, तादृशस्य चित्तस्य प्रसन्नता अत्यन्तं भयङ्करः भवति। अस्य अर्थः एवं विद्यते। तत्रैव सत् सप्तमी इति विषयम् अद्य पठामः। यथा मया अत्र उक्तं, पितरि आगच्छति सति पुत्रः अर्थात् रविः आगच्छति सति। सत् इति प्रातिपदिकस्य तस्य सप्तमी एकवचने रूपं भवति सति, है ना? तो पितरि आगच्छति सति पुत्रः आगच्छति, अत्र सति सप्तमी एकवचने अस्ति इति कारणेन पिता अपि सप्तमी एकवचने भवति। विशेषण भावसम्बन्धः अत्र भवति। यदा पिता आगच्छति तदा रविः आगच्छति, अर्थात् पुत्रः आगच्छति। अयमेव अर्थः अस्ति, परन्तु अत्र सत् सप्तमी द्वारा पिता आगच्छति सति पुत्रः आगच्छति इति अस्ति। पितरि आगच्छति सति पुत्रः, एतद् वयं सर्वे ज्ञातवन्तः। अत्र कतिचन वाक्यानि सन्ति, तद्वयं पश्यामः। शिक्षके आगच्छति सति छात्राः उत्थितवन्तः। यदा शिक्षकः आगच्छति, वयं सर्वे अपि यदा अस्माकं गुरवः कक्षां प्रति प्रविशन्ति तदा वयम् उत्तिष्ठामः। तथैव
शिक्षके आगच्छति सति छात्राः उत्थितवन्तः। यदा शिक्षकः आगच्छति तदा एव छात्राः उत्थितवन्तः, अयमेव अर्थः अस्ति। एवं प्रदीपे स्नानं कुर्वति सति जलागमनं स्थगितं, जलस्य गमनं स्थगितमस्ति स्नानं कुर्वति सति। पुत्रेषु आगच्छत्सु सत्सु माता सन्तुष्टा इत्युक्ते अत्र सत् इति तत्र पदस्य पदमेव वदामः। सत् इति पदस्य सप्तमी विभक्तेः बहुवचने तत्र सत्सु इति पुल्लिङ्गे किं भवति, सत्सु इति रूपं भवति, है न। किमर्थम् अत्र पुत्रः इति पुंलिङ्गपदमस्ति, पुत्रः, सत्यं खलु। अतः पुत्रेषु, पुत्रः अस्य सप्तमे एकवचने किं भवति, पुत्रेषु, यथा रामेषु तथैव पुत्रेषु। आगच्छत्सु, आगच्छत् इति रूपं भवति खलु, गच्छति गच्छतो गच्छन्तः एवं भवति खलु, गच्छत् गच्छतु गच्छन्तः इत्यादि अस्ति खलु, गच्छत् इति रूपं। तथैव आगच्छत्सु सप्तमे एकवचने आगच्छत्सु सत्सु माता सन्तुष्टा। यदा पुत्रः आगतः तदा माता सन्तुष्टा अभवत् इति। तथैव जनेषु कोलाहलं कुर्वत्सु सत्सु चोरः पलायितवान्। अहम् आदौ केवलं पठामि, भवन्तः केवलं शृण्वन्तु। कपिषु पश्यत्सु सत्सु हनुमान् समुद्रलङ्घनं कृतवान्। सीतायाः चिन्तयन्त्यां सत्यां, क्षन्तव्यः, सीतायां चिन्तयन्त्यां सत्यां रामदूतः आगतः। वानरीषु फलं चोरयन्तीषु सतीषु पितृव्यः प्रकोष्ठं प्रविष्टवान्। नारीषु जल्पन्तीषु सतीषु अंधकारः प्रसृतः। गायिकासु गायन्तीषु सतीषु श्रोतारः सन्तोषम् अनुभूतवन्तः। शबर्यां ध्यायन्त्यां सत्यां रामः प्रत्यक्षः जातः। सर्वेषु शयानेषु सत्सु चोरः गृहं प्रविष्टवान्। हरौ चेष्टमाने सति, यतोहि पुल्लिङ्गे अस्ति अतः सति। हरौ चेष्टमाने सति शिशुः अधः अपतत्। गोविन्दे प्रतीक्षमाणे सति पत्रवितारकः आगतः। लतायां एधमानायां सत्यां कीटाः बाधन्ते। लतासु कंपमानासु सतीषु फलानि पतितानि। सति इत्युक्ते अचिरात्, एवम् अस्ति खलु। यथा हिंदी भाषायां वदति खलु, कब जाएंगे, वो आने के बाद मैं जाऊंगा, है ना। वो जब आएंगे उसी समय मैं जाऊंगा, है ना। शीघ्र आगच्छ, जल्दी आइए। ऐसा अगर हम लोग किसी को बोलेंगे आप जल्दी आइए, तो मान लीजिए कोई भोजन कर रहा है, तो भोजन करते हुए किसी का दूरभाष आया कि आप यथाशीघ्र आइए, तो हम लोग बोलते हैं कि ठीक है, अभी तो भोजन कर रहा हूँ, भोजन करके ही तुरंत मैं आता हूँ, है ना। भोजन करते ही तुरंत में आता, वो करते ही तुरंत अचिरात तदानीमेव सत्वरात्। तो तस्मिन् समये सति इति अस्य प्रयोगः भवति। सत्यं खलु। एतत् उदाहरणं वयं दृष्टवन्तः। कतिचन वाक्यानि वयम् आदौ पश्यामः, अनन्तरं भिन्नं विषयं पश्यामः। यथा राम, अत्र रामे वदति सति, राम इति पुंलिङ्ग अस्ति,
पुंलिंग एकवचनं। राम रामे वदति सति, है ना, एक क्षण। हाँ, तो रामे वदति सति राम इति पुंलिङ्गशब्दः अस्ति, पुंलिङ्गपदम् अस्ति। वदति अपि पुंलिङ्गपदम् अस्ति, परन्तु वदत् इति प्रातिपदिकस्य वदति इति पदं सप्तमी एकवचने भवति, है ना। सप्तमी एकवचने किं भवति? वदति। वदति इत्युक्ते धातुरूपाणि न, अतः धातुरूपं नास्ति। यथा वयं वदामः खलु, रामः वदति, रामः वदति तदपि अस्ति धातुरूपं, परन्तु अत्र शब्दरूपम् अस्ति खलु, वदन्, वदन् वदन्तो वदन्तः भवति खलु, रामः वदन् अस्ति। तथैव वदन् अस्य सप्तमे एकवचने वदति इति भवति। रामे वदति सति, सति इत्युक्ते उसी समय, जब राम ने बोला है, सति। पुनः द्वितीयं वाक्यमस्ति राम लक्ष्मणयोः वदतोः, क्योंकि अत्र द्विवचन में है ना, राम भी है लक्ष्मण भी है, तो राम और लक्ष्मण सप्तमी द्विवचन, पुंलिंगे सप्तमी द्विवचन के कथं भवति? राम लक्ष्मणयोः। इधर राम लक्ष्मणयोः सप्तमी द्विवचन में हुआ है, अतः वदतोः ये भी सप्तमी द्विवचन में ही होगा। अतः राम लक्ष्मणयोः वदतोः सतोः, सत् अस्य सप्तमी द्विवचने सतोः, है ना। ये विशेष विशेषण संबंधः। राम लक्ष्मणयोः वदतोः सतोः, है ना, पुंलिंगे द्विवचनं, सप्तमी द्विवचनम् इति। तथैव राम लक्ष्मण भरतेषु वदत्सु, है ना, राम लक्ष्मण भरतेषु सप्तमी बहुवचने अस्ति पुंलिंगे। राम लक्ष्मण भरतेषु वदत्सु सत्सु, सत्सु एवं सप्तमी बहुवचन में ही होगा पुंलिंगे, है ना। तो राम लक्ष्मण भरतेषु वदत्सु सत्सु, है ना, ऐसा रूप होगा, वाक्य का निर्माण ऐसे होगा। अनंतरम सूतायां वदन्त्यां सत्यां, ये स्त्रीलिंग में है। सूता इत्युक्ते पुत्री इत्यर्थ, है ना। तो सूतायां, यथा लता, लता इति पदस्य सप्तमी एकवचने किम् अस्ति रूपम्? लता इति पदस्य सप्तमी एकवचने किं रूपम् अस्ति? लतायां। लतायां। तो एषः पाठः पूर्वं पाठितः वा? अच्छा। मानसी भगिनी, अद्य तु दशम अध्यायः अस्ति। अनन्या भगिनी, दशम वा? आम्। ओहो, अहं चिन्तितवती पुनः स्मरणं कृत्वा अग्रे भवान् गमिष्यति इति। ओहो, अच्छा अच्छा। दशमः अस्ति वा? एकक्षणम्।
अहम् अत्र तु नवमेव लिखितमस्ति, अतः नवमं पठितवान् प्रायः। एकक्षणम्, इयं नवमम् उद्घाटयामि। हाँ ओह अच्छा अच्छा, हाँ आ रहा हूँ कटुलिया। आओ करके मैं प्रकट नहीं एक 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 क्षण। अच्छा अच्छा, भवतु तर्हि अत्र सत्यं भवती उक्तवती, अन्यथा मम एतदेव आसीत्, इत्युक्ते नवममेव अहं पाठयन् आसम्। भवतु। तो अत्र वयम् आदौ पश्यामः, दशमः पाठः, उत्तिष्ठत जाग्रत प्राप्य वरान्निबोधत। इत्युक्ते वरान्निबोधत, महोदय उत्तिष्ठ। स्क्रीन् हा, एतत् स्क्रीन् न वाट्साप् वाट्साप् स्क्रीन् न दृश्यते। एकक्षणम्, चाप दिए चाप दिए। the mouth is unmute अस्ति, कथं म्यूट् भविष्यति? अधुना दृश्यते वा स्क्रीन्? आमाम्। हा, दृश्यते खलु स्क्रीन् इदानीं? आम्। हा, उत्तिष्ठत जाग्रत प्राप्य वरान्निबोधत, है ना? अत्र अस्ति, वयम् एतत् प्रसिद्धं वाक्यमस्ति, एतत्तु वयं प्रायः सर्वेपि जानीमः, है ना? सर्वेपि एतत् वाक्यं वयं श्रुतवन्तः। उत्तिष्ठ, उत्तिष्ठ जाग्रत, यावत्पर्यन्तं ज्ञानप्राप्तिः न भवति तावत्पर्यन्तं मा शपथ, इत्युक्ते निद्रां मा कुरु, शीघ्रं उत्तिष्ठत जाग्रत प्राप्य वरान्निबोध। एतत् उपनिषद् वाक्यमस्ति, प्रायः कठोपनिषदि अयम् एतत् वाक्यं, इदं वाक्यं कठोपनिषदि अस्ति, है ना? कठोपनिषदि इदं वाक्यमस्ति। सूर्ये अस्तं गते सति वयं गृहं प्रत्यागतः। एतत् तदेव अस्ति यत् मया उक्तं, सति अत्र प्रयोगः जातः। यदा सूर्य अस्तः गतः, यथा यथा सूर्य अस्तं गतं, तदा वयं गृहम् आगतवन्तः इत्येव अस्य अर्थः। जब सूर्यास्त हुआ है, उसी समय हम लोग घर आए हैं, है ना? तो सूर्ये अस्तं गते सति
वयं गृहं प्रत्यागताः। शिक्षके आगते सति छात्राः तूष्णीम् अभवत्। श्रीरामे वनं गते सति दशरथः प्राणान् अत्यजत्। कौशल्यायाम् आगतायां सत्यां सीता उत्थितवती। त्वयि आगते सति अहं गृहे गृहे न आसम्। घण्टायां वादितायां सत्यां सर्वे छात्राः गतवन्तः। समये प्राप्ते सति सर्वे छात्राः गतवन्तः। वसन्तकाले सम्प्राप्ते सति कोकिलः कूजन्ति। पुत्रेषु परीक्षायाम् उत्तीर्णेषु सत्सु माता सन्तुष्टा। अस्मासु आगतेषु सत्सु किमर्थं भवन्तः तूष्णीं स्थितवन्तः? अस्मासु आगतेषु, हम लोग जब आए आप लोग क्यों चुप हो गए? इस अर्थ एवं अस्ति। धनिकेन धने दीयमाने सति भिक्षुकाः आगताः। सर्वेषु शयनेषु सत्सु चोरः गृहं प्रविष्टवान्। भक्तैः ध्याने क्रियमाणे सति वार्तालापं मा कुरु। राहुना चन्द्रे ग्रास्यमाणे सति भोजनं न करणीयम् इति अस्ति। त्वया गीते गीयमाने सति सर्वाः तूष्णीम् अनुभूतवत्यः। बालिकायाम् आगतवत्यां सत्यां जनाः करताडनं कृतवन्तः। वृक्षे पतितवती सति वाहनानि स्थगितानि। पुरौ आहूतवती सति शिष्याः आगतवन्तः। अत्र आहूतवती इत्युक्ते तद् स्त्रीलिङ्गपदं तद् नास्ति। अस्माकम् अस्ति खलु तद् गतवान् गतवती आहूतवान् आहूतवती तत् तथा नास्ति। अत्र पतितवती आहूतवती एतदस्ति आहूतवत्। अस्य सप्तमी एकवचने आहूतवती शब्दरूपम् अत्र अस्ति। पितामह्यां धान्यं स्थापितवत्यां सत्यां पक्षिणः समागताः, है ना। सूचनां दत्तवती राज्ञी सैनिकाः धावितवन्तः। एतावत्पर्यन्तं वयं पूर्वपाठे अपि वयं ज्ञातवन्तः यथा अस्माकं गुरोः आचार्यस्य यदा आसीत् कक्षा तदा वयं सर्वे अपि ज्ञातवन्तः। अत्र बांग्ला भाषा एवं उक्तमस्ति আমরা জেনেছি যে সতি সপ্তমী বা ভাবে সপ্তমীর প্রয়োগে দুইটি ক্রিয়ার মধ্যে জ্ঞাপকের সম্বন্ধ হয়। উদাহরণস্বরূপ প্রথমা ক্রিয়া দ্বিতীয় ক্রিয়ার সময় সূচিত করে। পূর্ববর্তী পাঠে আমরা দেখেছি জ্ঞাপক ক্রিয়া প্রথমা ক্রিয়া ও দ্বিতীয় ক্রিয়ার সংকেত দেয় না। বর্তমান কালে সত্রি সানচ প্রত্যয় বিশিষ্ট হয়। কোনো কোনো ক্ষেত্রে জ্ঞাপক ক্রিয়া অন্য কোনো প্রত্যয় বিশিষ্ট হতে পারে না। तो ज्ञापक संबंधः अत्र भवति। उदाहरणं पश्यामः। सूर्ये अस्तं गते सति वयं गृहं प्रत्यागताः। सूर्ये अस्तं गते सति वयं गृहं प्रत्यागताः। धनिकेन धने दीयमाने सति भिक्षुकाः आगताः। बालिकायाम्
आगतवत्यां सत्यां जनाः करतारणं कृतवन्तः। पूर्वतनपाठे वयं दृष्टवन्तः, पूर्वतनपाठे यत् अस्ति तद् सामान्य सत् सप्तमी प्रयोगाः तत्र आसन्। इत्युक्ते तत्र कुत्र नवमे पाठे। दशमे किमस्ति, सामान्य अत्र शत्रि शानच् प्रत्ययस्य अपि सामान्य विशेष अध्ययनम् अपि अत्र अस्ति। शत्रि शानच् उभयोः सामान्य विशेषेण अत्रापि विशिष्ट अध्ययनमपि अत्र अस्ति। कतिचन उदाहरणानि वयम् अत्र पश्यामः। बालके यथा बालके गते सति, बालके अत्र पश्यन्तु, बालके गते सति गते बालिके गतवती सति, है ना। बालके गते सति बालिके गतवती सति भवति। पुल्लिंगे स्त्रीलिंगे सामान्य भेदः अत्र अस्ति, है ना। यथा सप्तमी पुल्लिंगे सप्तमी एकवचने गते इति भवति, स्त्रीलिंगे सप्तमी एकवचने गतवती इति भवति। तो बालिके गते, बालिके बालके गते बालके गतवती सति, गते अपि भवति गतवती अपि भवति। अत्र एवं नास्ति पुल्लिंग स्त्रीलिंग इति विषयः नास्ति, गते अपि भवति गतवती अपि भवति। गति अर्थे यथा गमनक्रिया भवति खलु, गमनक्रिया भवति, तो गतवत् अस्य यथा भगवत्, भगवत् इति प्रातिपदिकं भगवान् इति भवति, तथैव सप्तमी एकवचने गतवती भगवती इति भवति। तथैव गतवत् अस्य अर्थः सप्तमी एकवचने गतवती अपि भवति। पुनः गतः अस्य अर्थः गते तदपि भवति, गतः गते, है ना। यथा अत्र अहम् एकवारं लिखामि, एकक्षणम्, एवं ज्ञायते वा। गतः, बालकः गतः इति अस्ति अत्र। अस्य सप्तमे एकवचने कथं भवति रूपं, सप्तमे एकवचने रूपं कथं भवति गतः अस्य? वदन्तु कथं भवति? गतः एकवचने गतः, बालकः गतः, गतः अच्छा, बालकः अस्य सप्तमे एकवचनं किम् अस्ति? रामः इति पदस्य सप्तमी एकवचने रामे, बालके, बालके अथवा रामे, रामः रामे इति भवति, अथवा बालकः बालके। गतः कथं भवति? गते, गते, सत्यं खलु, गतः गते भवति। तथैव भगवत् इति पदमस्ति, चिन्तयतु, भगवत् सप्तमी एकवचने भगवती इति भवति, सप्तमी एकवचने भगवती। तो भगवत् इति प्रातिपदिकस्य सप्तमी एकवचने भगवती। पुनः गतवत् अस्य किं कथं भवति सप्तमी एकवचने? भगवत् यदि भगवती भवति तर्हि गतवत् किं भवति? गतवती, गतवती, सत्यं खलु। तथैव अत्र गतवती अत्र पुल्लिंगे एव अस्ति, स्त्रीलिंगं मया उक्तं तथा नास्ति। तो गते अपि पुल्लिंगे, बालके गते अथवा बालके गतवती सति, उभयमपि अत्र भवति, है ना।
पुनः बालकयोः गतयोः अत्र द्विवचनमस्ति सप्तमी द्विवचने बालकयोः गतयोः अभवत् पुनः बालकयोः गतवतोः सतोः है ना द्विवचनमस्ति खलु सप्तमी द्विवचने गत गतोः इति तथा भवति सम्यक् पुनः बालकेषु गतेषु है ना बालकेषु गतेषु बालकेषु गतवत्सु सत्सु सत्यं खलु एवं भवति बाली एव स्त्रीलिङ्गे बालिकायां गतायां बालिका गता इति वयं वदामः खलु बालिका गता लता गता रमा गता सा गता इत्यादि इत्यादि वयं वदामः तो बालिका अस्य सप्तमी एकवचने बालिकायां सत्यं खलु बालिका सप्तमी एकवचने बालिकायां बालिका बालिकायां रमा रमायां है ना नासिका नासिकायां पेटिका पेटिकायां तथैव गता गतायां सत्यं खलु गता गतायाम् इदानीं गता बालिकायां गतायां सति गतायां सत्याम् इति सप्तमी स्त्रीलिङ्गे अस्ति सत्यं तथैव एकविधम् अत्र भवति द्वितीयविधं किं भवति बालिकायां गतवत्यां सत्यां बालिकायां गतवत्यां सत्यां गतवती है ना यथा गतवती गतवान् गतवती भवति खलु तो गतवती अस्य सप्तमी एकवचने गतवत्यां नदीवत् गतवती गतवत्यां सति सत्याम् एवं स्पष्टं भवति वा अथवा ज्ञायते वा किं मया किम् उच्यते इदानीं स्पष्टता भवति वा आं भ्राता हा स्पष्टं भवति खलु समस्या भवति सूचयतु किञ्चित् सूक्ष्मतया वयं पश्यामश्चेत् तर्हि अवगमनं निश्चयेन भवति बालिकयोः गतयोः है ना तथैव बालिकयोः गतवत्योः सत्योः बालिकासु गतासु बालिकासु गतवतीषु नदीवत् भवति अत्र गतवतीषु सतीषु एवं कारणं सुतरां ज्ञापक क्रियाटी सत्रि शानच कर्मणि शानच ता तवतु प्रभृति जे कोनो प्रत्यय विशिष्ट होते पर किछु विशिष्ट उदाहरण याने गच्छति सति वृक्षः पतितः एतत् शत्रि प्रत्यय अस्ति शत्रि प्रत्यय अत्र गच्छति इति अस्ति शानच मध्ये किम् अस्ति सस्येषु वर्धमानेषु सत्सु कृषकः सन्तुष्टः है ना सस्येषु वर्धमानेषु जब सस्य बढ़ रहे थे उसी समय कृषक संतुष्ट हुआ सस्येषु वर्धमानेषु सत्सु कृषकः सन्तुष्टः नेक्स्ट पितरी गते सति बालकः क्रीडाम् आरब्धवान् पितरी गते सति बालकः क्रीडाम् आरब्धवान् मया पुस्तके पठ्यमाने संभाषणं मा कुरु मया पुस्तके पठ्यमाने सति संभाषणं मा कुरु पितरी दृष्टवती सति बालकः धावितवान् कार्ये कृते सति गृहं गम्यताम् यदा कार्यं समाप्तं भवति तदा गृहं गच्छतु इत्यर्थः तो कार्ये कृते सति गृहं गम्यताम् इति अभ्यासं कुर्मः हनुमति आगते सीता सन्तोषम् अनुभवत् हनुमति आगते सति सीता सन्तोषम् अनुभवत्
अन्वभवत् एवं भवति, अथ अनुभवं कृतवती, संतोषम् अनुभूतवती इत्यर्थः। अन्वभवत्। तो हनुमति आगते सति सीता संतोषम् अन्वभवत्। रामलक्ष्मणयोः आगतवतोः सति राक्षसाः पलायितवन्तः। विमानेषु आगतेषु सति बान्धवाः धावितवन्तः। विमानेषु आगतेषु सति बान्धवाः धावितवन्तः। शिशुषु रुदितवत्सु, एकक्षणम्, अत्र सति न भवति खलु, अत्र तु विमानेषु आगतेषु सत्सु भवति। विमानेषु आगतेषु सत्सु बान्धवाः धावितवन्तः। शिशुषु रुदितवत्सु सत्सु मातरः खिन्नाः जाताः। सर्वैः भोजने क्रियमाणे सति ते ताम्बूलम् आनीतवन्तः। तेन लेखे लिख्यमाने अतिथयः समागतः। अंतिमं वाक्यं यदस्ति तेन लिख्यमाने अतिथयः समागतः। सत् सप्तमी प्रयोगे अस्य कथं भवति वाक्यनिर्माणं? कः वक्तुं शक्नोति? अंतिमं यदस्ति एतद् वाक्यं कः वक्तुं शक्नोति? अदिति, रुमि, अनन्या इत्यादि शक्नुवन्ति वा? तेन लेखे लिख्यमाने सति अतिथयः समागतः। हाँ, अतिथयः समागतः। समागतः। हाँ, एवम्। एतावत् पर्यन्तं स्पष्टम् अस्ति वा? आं भ्राता। अग्रे किमस्ति पश्यामः। एतेषां सप्तमी रूपं लिखत। पार्वती प्राप्ता। प्रथम बालिका गता, बालिकायां गतायां, बालिका गता, तो बालिकायां गतायां, पार्वती प्राप्ता। अस्य सप्तमी रूपं कथं भवति सप्तमी एकवचने? पार्वत्यां प्राप्तां। न, प्राप्ता अपि सप्तमी भविष्यति खलु सप्तमी एकवचने। कथं भवति? पार्वत्यां प्राप्तायां। हाँ, उत्तमं। पार्वत्यां प्राप्तायां। यदि सती इति भवति अत्र तर्हि कथं भवति? तस्य रूपं पूर्णं वाक्यं कथं भवति? पार्वती प्राप्ता सती इति चिन्तयतु। अस्य सप्तमी एकवचने कथं भवति? पार्वत्यां सती प्राप्तायां। न, सती तो अनंतरम भवति। जब पार्वती पहुंचे हैं, उसी समय कुछ दूसरा कार्य हुआ है। तो दूसरा कार्य क्या है वो वाला वाक्य इधर नहीं है, केवलम इतना तक ही है। पार्वत्यां प्राप्तायां, पार्वती जब पहुंचे हैं, पार्वत्यां प्राप्तायां सत्यायां, सत्याम एवं भवति। पुनः वृक्षाः कंपिताः, सप्तमी एकवचनं कथं भवति? वृक्षायां कंपितायां। न, वृक्षः पुंलिंग अस्ति खलु, पार्वती स्त्रीलिंगे आसीत् अतः पार्वत्यां ऐसा हुआ था, एवं अभवत्। वृक्षः रामवद् अस्ति। वृक्षे कंपिते। वृक्षे कंपिते सत्यम्, अत्र एकवचने, परन्तु अत्र बहुवचने अस्ति। वयं बहुवचनमपि वदामः, वृक्षेषु कंपितेषु। कंपितेषु। अनन्तरं महिलाः रुदितवत्यः। कथं भवति अस्य?
सप्तमी बहुवचने रुदितवत् अस्ति खलु एकवचने प्रातिपदिकं तो रुदितवती स्त्रीलिंगे नदीवत् अस्ति रुदितवती तो महिलासु रुदितवतीषु सतीषु महिलासु रुदितवतीषु सतीषु एवं भवति रूपम् पर्णानि पतितानि कथं भवति बहुवचने अस्ति सप्तमी बहुवचने पर्णानि पतितानि कथं भवति वदतु पर्णेषु कथं भवति पर्णेषु पतितेषु सतीषु हाँ न सतीषु न भवति सत्सु भवति पर्णम् अत्र कस्मिन् लिङ्गे अस्ति नपुंसकलिङ्गे अस्ति खलु पर्णम् इति तो पर्णेषु पतितेषु सत्सु इत्येव भवति है न पुष्पं विकसितम् एक कथं भवति पुष्पे विकसिते सति इत्येव भवति मित्रं धावितवत् मित्रे धाविते सति है ना एवमेव भवति रूपम् यानानि गतवन्ति यतोहि गतवत् अस्ति तस्य बहुवचने यानानि गतवती तर्हि कथं भवति रूपम् यानेषु गतवत्सु है ना प्रमिला पठितवती कथं भवति सप्तमी एकवचने प्रमिला अकारान्त अस्ति प्रमिलायां पठितवत्यां सुधीन्द्रः नीतवान् सुधीन्द्रे कथं भवति सुधीन्द्रे नीतवान् अस्य कथं भवति नीतवती एक क्षणं नीतवती पठितवती धावितवती अत्र धावितवती भवति मित्रे धावितवती भवति कारणं धावितवत् अस्य सप्तमी एकवचने धावितवती प्रमिला पठितवत्यां सुधीन्द्रे नीतवती शिक्षिकाः पठितवत्य कथं भवति शिक्षिकासु पठितवतीषु है ना उच्यमानः विषयः उच्यमाने विषये श्रूयमानानि गीतानि कथं भवति श्रूयमानानि गीतानि श्रूयमानेषु गीतेषु रक्षमाणाः शिशवः रक्षमाणेषु शिशुषु है ना नियमाना पुत्री नियमानायां पुत्र्याम् अत्र स्त्रीलिङ्गं भवति गृह्यमाणः दण्डः गृह्यमाणे दण्डे पुंलिङ्गः अस्ति आवरणे दत्तानां शब्दानां सत् सप्तमी रूपं लिखतु अत्र सत् सप्तमी मिलित्वा एव लिखामः पिता गतः शिशुः रुदितवान् कथं भवति पितरी गते सति शिशुः रुदितवान् सम्यक् खलु पितरी गते सति शिशुः रुदितवान् मधुरं क्रियमाणम् अग्रजः आह्वयति एतद् वदतु कोऽपि मधुरं क्रियमाणम् अग्रजः आह्वयति अस्य सत् सप्तमी रूपं कथं भवति
हाँ अदिति वदतु कथं भवति सत् सप्तमी रूपम् मधुरं क्रियमाणं कथं भवति मधुरे क्रियमाणे सति अग्रजः आह्वयति नागराजः हसितवान् नागराजः नागराजे हसितवते सति नागवेणी दृष्टवती। अत्र हसितवान् अस्ति खलु आम्। हाँ यथा गतवान् अस्य सप्तमी एकवचने गतवती भगवान् भगवती हसितवान् नागराजे हसितवती सति नागवेणी दृष्टवती। उत्तमम् कपाटिका उद्घाटिता वस्त्राणि पतितानि कपाटिकायाम् उद्घाटितायां सति वस्त्राणि पतितानि। उत्तमम् विवाहः सम्पन्नः बान्धवाः निर्गताः विवाहे सम्पन्ने सति बान्धवाः निर्गताः। उत्तमम् परीक्षाः समाप्ताः बालाः प्रसादार्थं क्षम्यतां प्रवासार्थं गतवन्तः परीक्षायां समाप्तायां सति बालाः प्रवासार्थं गतवन्तः। उत्तममस्ति परन्तु अत्र बहुवचने अस्ति खलु परीक्षासु समाप्तासु सति बालाः प्रवासार्थं गतवन्तः। अत्र परीक्षा कस्मिन् लिङ्गे अस्ति स्त्रीलिङ्गे अस्ति खलु परीक्षा लतावत् समाप्ता अपि स्त्रीलिङ्गे अस्ति तर्हि सति अपि स्त्रीलिङ्गे बहुवचने भवति सप्तमी बहुवचने सतीषु परीक्षासु समाप्तासु सतीषु बालाः प्रवासार्थं गतवन्तः। हाँ जलं नियमानं घटः पतितः जले नियमाने सति घटः पतितः। हाँ जलं नियमाने सति घटः पतितः भवनानि निर्मीयमाणानि विद्युत् सम्पर्कः प्राप्तः भवनेषु निर्मीयमानासु सत्सु विद्युत् सम्पर्कः प्राप्तः। निर्मीयमाणेषु भवति निर्मीयमाणेषु सत्सु एवम् उदाहरणानुगुणं वाक्यानि परिवर्तयत यदा वाहनम् आगतं तदा आरक्षकः स्थगितवान् वाहने आगते आरक्षकः स्थगितवान् यदा वृष्टिः आगता तदा वस्त्राणि आर्द्राणि तो कथं भवति यदा वृष्टिः आगता तदा वस्त्राणि आर्द्रितानि वृष्टिः कथं वृष्ट्यां सप्तमी एकवचने वृष्ट्यां भवति खलु वृष्ट्याम् आगतायां वस्त्राणि आर्द्राणि सति अत्र मास्तु इति केवलं वृष्ट्याम् आगतायां वस्त्राणि आर्द्राणि उपहारः क्रियमाणः यदा उपहारः क्रियमाणः आसीत् तदा सेविका पठितवती तर्हि कथं भवति उपहारे क्रियमाणे सेविका पतितवती है ना यदा देशः सुभिक्षः जातः तदा जनाः सन्तुष्टाः एतद् वदतु यदा देशः सुभिक्षः जातः तदा जनाः सन्तुष्टाः देशे सुभिक्षे जाते जनाः सन्तुष्टाः है ना देशे सुभिक्षे जाते जनाः सन्तुष्टाः
यदा विज्ञापिका प्राप्ता तदा सः धनं दत्तवान्। कथं भवति? विज्ञापिकायां प्राप्तायां सः धनं दत्तवान्। यदा शिशुना स्वप्नः दृश्यमानः आसीत् तदा उच्चैः क्रन्दनं श्रुतम्। शिशुना स्वप्ने दृश्यमाने सति अथवा सति मास्तु, शिशुना स्वप्ने दृश्यमाने उच्चैः क्रन्दनं श्रुतम्। पदसंग्रहः केचन सन्ति अत्र। लव इति अस्ति, लाफ् कर, लभते लभ्यते लप्स्यते, अलभत् इत्यपि भवति। अलभत् वा अस्य अलभत् अस्यैव सप्तमी एकवचने लभते लभ्यते अथवा लप्स्यते, पुनः लब्धव्यं लम्भनीयं, लब्धव्यं लम्भनीयं नत्वु निजन्तम्, लब्धः लब्धा लब्धं, लब्धः लब्धा लब्धम् इति भवति। लब्धवान् भवति लब्धवान् लब्धवती पुंलिङ्गे स्त्रीलिङ्गे, लब्धमानः लब्धमाना, लब्ध्वा उपलभ्य है ना, उपलभ्य। अरे इतोपि अस्ति लब्धुं, काटा इत्युक्ते लू अर्थात् काटा, लूनानि लूयते, लूनाति लूनाति अर्थात् तं काटः खलु, कण्टकं यद् भवति तदस्ति। लूनाति लूयते लुविष्यति, है ना। लुनाति लुयते लुविष्यति बहु भविष्यत्कालम् अस्ति। अत्र लप्स्यति अत्र भविष्यत्कालमेव अस्ति। लुवितव्यं लवितव्यं लवनीयम् एतदस्ति। उभयमपि समानम् अस्ति, वयं जानीमः। लूनः अथवा लूना अथवा लूनं, लूनवान् लूनवती, लूनन् लूनति, लुवित्वा उल्लुय, इतोपि अस्ति लवितुं, लवितुं तुमुन् प्रत्ययः अस्ति। वद वदति उच्यते वदिष्यति, एतत् जानीमः वयं। वदितव्यं वदनीयम्, उभयमपि समानम्। उदितः उदितः इत्युक्ते उक्तः इत्यर्थः, उक्तः अवदत् इत्यर्थः। उदितः उदितः इति सूर्य उदितः इति नास्ति, उदितः इत्युक्ते उक्तः इत्यर्थः। उदितः उदितः उदितम्, उदितवान् वा उदितवती, वदन् वदन्ति, पुंलिङ्गे वदन् स्त्रीलिङ्गे वदन्ति। उदित्वा त्वाच् प्रत्यय अनियुद्य इति अस्ति, पुनः वदितुम् इति अस्ति। वस् वसति उष्यते वत्स्यति, वस्तव्यं वसनीयम्, उषितः उषिता उषितम्। उषिता इत्युक्ते वस् धातु एव अस्ति, है ना। उषितवान् उषितवती, वसन् वसन्ति, उषित्वा उशिन्यूष्य उशिन्यूष्य एवं भवति। त्वाच् ल्याप् प्रत्ययः। तुमुन् अस्ति वस्तुं वस्तुम् अर्थात् उपवेष्टुम् अथवा वस्तुम् इत्यर्थः। वृद्धिः वृद्धिभावः। वर्धते वर्धते वर्धिष्यते, वर्धितव्यं वर्धनीयं, है ना। वर्धितः वर्धिता वर्धितं, वर्धितवान् वर्धितवती, पुनः वर्धमानः वर्धमाना, वर्धयित्वा संवर्ध्य, सम उपसर्ग अपि अस्ति। वर्धितुं तुमुन् प्रत्यय वर्धितुम्। अत्र
एका प्रहेलिका अस्ति, अत्र एका प्रहेलिका अस्ति। वयं प्रहेलिकाम् एकवारं पठामः। अत्र एवमस्ति, का कान्ता काली कालिया रातेः, है ना। का कान्ता कालिया रातेः पुनरर्थे किम अव्ययम किम वन्द्यम सर्वदेवानां फलेषु किमु सुन्दरम। का कान्ता, कान्ता नाम अस्य कान्ता इति पदस्य अर्थः वयं जानीमः, शास्त्रेषु अपि पठामः। कान्ता यः कश्चित् कान्तावीरः गुरुः अस्ति खलु मेघदूते, है ना। तथैव कान्ता इत्युक्ते कान्तास्य पदस्य को अर्थः? पत्नी, पत्नी। हाँ, तत्र अस्ति खलु काव्यप्रकाशस्य काव्यप्रयोजनम् अस्ति खलु, कान्ता संहिततयोपदेशयुजे। कान्ता अर्थात् पत्नी इति। का कान्ता, का पत्नी कलिया रातेः, है ना। इत्युक्ते तत्र कालिया रातेः अर्थात् कश्चन राक्षसः अथवा सर्पसदृशः कश्चन आसीत्, तस्य नाम आसीत् कालिया इति अस्ति, कालिया नागी। तो तस्य रातेः इत्युक्ते षष्ठी एकवचने शत्रुः इत्यर्थः अस्ति, न। तो कालिया इति नाम्ना यः शत्रुः अस्ति, तस्य पत्नी का अस्ति। पुनरर्थे किम अव्ययम्, पुनः अर्थे अत्र अव्ययं किम् अस्ति? किं वन्द्यं सर्वदेवानां, किं वन्द्यं सर्वदेवानां, सर्वदेवानां वन्दनीयं किम् अस्ति? फलेषु किं सुन्दरम्। फलेषु नाम यानि फलानि सन्ति, तेषु फलेषु उत्तमं सुन्दरं सर्वोत्कृष्टं फलं किम् अस्ति? अवगतं वा? पुनः वदामि वा? कालिया नाम्ना कश्चन शत्रुः आसीत्, तस्य पत्नी का इति उक्तम्। कस्य शत्रु? कस्य शत्रु? शत्रु इत्युक्ते नारायणस्य। यदा नारायणः आसीत्, नारायणस्य शत्रुः कालिया इति आसीत् खलु, तस्य कान्ता पत्नी का अस्ति? पुनः अत्र उक्तं पुनरर्थे किम् अव्ययम्, पुनः इति अस्ति खलु, पुनः इति अव्ययपदम् अस्ति। अत्र किम् अव्ययपदम् अस्ति? किम् अव्ययम् अस्ति अत्र, है ना। पुनः अत्र किम् अव्ययम् अस्ति? किं वन्द्यं सर्वदेवानां, सर्वेषां देवतानां वन्द्यं किम् अस्ति, वन्दनीयं किम् अस्ति? सर्वे देवताः कस्य वन्दनां कुर्वन्ति? फलेषु किं सुन्दरम् अस्ति, फलेषु सर्वोत्कृष्टं किम् अस्ति इति अर्थः एवमस्ति। अत्र उक्तमस्ति मातुलिंगम एकटी विशिष्ट प्रकार लेवु। अच्छा, लेवु इति अस्ति अस्य उत्तरं। मातुलिंगम यदस्ति एकं विशिष्ट प्रकारं लेवु अस्ति, अस्य उत्तरम् एवं भवति। स्पष्टमस्ति वा अत्र?
आकान्ता कलया रातेः पुनरर्थे किमव्ययम् किं वन्द्यं सर्वदेवानां फलेषु किं सुन्दरम्। एवमस्ति। प्रहेलिका अस्ति खलु, प्रहेलिका तु तथैव भवति, प्रहेलिकावत् एव भवति। अग्रे किमस्ति, এখানে কালিয়া নাগের শত্রু শ্রীকৃষ্ণ, তার পত্নী হচ্ছে মা। মা শব্দের অর্থ লক্ষ্মী। পুনঃ অর্থে প্রযুক্ত অব্যয় তু, পুনঃ অর্থে অব্যয় হচ্ছে তু। সমস্ত দেবতাদের বন্ধনের লিঙ্গ হচ্ছে শিবলিঙ্গ, অর্থাৎ মা এবং তু, প্রযুক্ত অব্যয় হচ্ছে তু, মা তু, আর বন্ধনীয় হচ্ছে লিঙ্গ, है ना, শিবলিঙ্গের কথা বলতো, তো মাতু লিঙ্গম, অর্থাৎ এক প্রকার লেবুর কথা বলেছে। पुनः एकं सुभाषितम् अत्र अस्ति, सुभाषितं पठामः। ऐश्वर्यस्य विभूषणं सुजनता, शौर्यस्य वाक्संयमो, ज्ञानस्योपशमः, श्रुतस्य विनयो, वित्तस्य पात्रे व्ययः, आक्रोधस्तपसः क्षमा, प्रभवितुर्धर्मस्य निर्व्याजता, सर्वेषामपि सर्वकारणमिदं शीलं परमं भूषणम्। अस्य अर्थः एवमस्ति, ऐश्वर्यं विभूषणम्। ऐश्वर्यं वयं जानीमः, ऐश्वर्यम् इत्युक्ते अस्माकं सौन्दर्यं वा ऐश्वर्यं, है न, तस्य भूषणं सुजनता अस्ति। सुजनम् इत्युक्ते भूषणम् इत्युक्ते, विभूषणम् इत्युक्ते अस्माकम् अलङ्कारः, है न, अलङ्कारः। शौर्यस्य वाक् संयमो, शौर्यस्य वाक् संयम इत्युक्ते अस्माकं यत् वाक् अस्ति खलु, इत्युक्ते अस्माकं मुखम् अस्ति, कथनं यद् अस्ति, यद् वयं वदामः सदा, तस्य संयम, बाङ्ग्ला मध्ये संयम वदति खलु, तस्य संयमः इत्युक्ते कंट्रोल, वाक् कंट्रोल, है ना। यदि अस्माकं वार्तायां यदि वयं कंट्रोल कर्तुं शक्नुमः, यत्किमपि मनसि मुखे यत्किमपि आगच्छति तद् यदि वयं न वदामः, तर्हि अस्माकं तस्य अपि शौर्यस्य वर्धनं भवति। अस्य अर्थः एवमस्ति, वाक् संयमं कुर्मश्चेत् अस्माकं तदानीमपि शौर्यस्य इत्युक्ते ऐश्वर्यस्य, शौर्य इत्युक्ते ऐश्वर्यस्य अथवा शौर्यस्य वर्धनं भवति, अर्थात् एवमस्ति। तो वाक्शौर्यं किमस्ति, वाक् संयमः इति अस्ति। ज्ञानस्य पशमः श्रुतस्य, ज्ञानस्य पशमः श्रुतस्य विनयो, वित्तस्य पात्रे व्ययः, है ना। श्रुतस्य, श्रुतस्य इत्युक्ते श्रवणस्य अर्थः अस्ति। विनयः वित्तस्य पात्रे व्ययः। अत्र यत् अस्माकं विनयः खलु, विनम्रता, यत् विनम्रता अस्ति तदेव अस्माकं ज्ञानस्य परिचयः। अस्माकं ज्ञानम् अस्ति परन्तु अस्मासु विनम्रता, विनयः नास्ति। विद्या ददाति विनयम् अस्ति खलु,
विनम्रता नम्रता भावः अस्मासु नास्ति। अतः नम्रता भावः अथवा विनम्रता भावः एव ज्ञानस्य अलङ्कारः अथवा ज्ञानस्य भूषणम् इति अस्ति। पुनः वित्तस्य पात्रे व्ययः। कस्य व्ययः? वित्तस्य व्ययः। पात्रे, पात्रे इत्युक्ते कस्यापि एकं पात्रं, पात्रम् इत्युक्ते तत्र तत् पात्रं न, पात्रम् इत्युक्ते अत्र व्यक्तिः कश्चन सज्जनः इति उक्तं। पात्रे सज्जने यदि धनं सज्जनाय दद्मश्चेदेव तस्य उपयोगः सम्यक् भवति। यदि सज्जनस्य कृते धनं न दद्मश्चेत् तर्हि तस्य दुरुपयोगः भवति। हम लोग सज्जन को धन देंगे तो उसका सदुपयोग वो कर सकता है, दुर्जनों को धन देंगे तो उसका सदुपयोग नहीं करेंगे, है ना। अतः धन देना भी वो सज्जन को धन देना है, ऐसा कहा है। आक्रोधस तपसः। तपसः जो तापस है, जो तपस्या करते हैं, है ना, जो लोग तपस्या करते हैं उसका ही वो लोग क्रोधित नहीं होते हैं। जो क्रोधित होते हैं वो तापस नहीं है ना, वो योगी नहीं है। तापस तो वो है जो क्रोध ना करे। यदि कोई क्रोध करता है और अपने आप को तापस बोलते हैं तो वो तापस नहीं है। तापस का मूल अलंकार है अक्रोध, है ना, क्रोध ना करना। क्षमा प्रभवितुर धर्मस्य। क्षमा प्रभवितुः धर्मस्य निर्व्याजता, है ना। अत्र उक्तमस्ति क्षमा यदस्ति, क्षमा प्रभवितुः। प्रभवितुः इत्युक्ते प्रभः इत्युक्ते प्रभु, यः राजा भवति, है ना, सः तस्य अलङ्कारः भवति क्षमा इति। यदि राजा क्षमां कर्तुं न जानाति तर्हि सः कथं राजा, कीदृशः राजा? प्रजानां कृते सः क्षमाभावः नास्ति। अतः प्रजानां कृते राज्ञः अलङ्कारः अस्ति क्षमा इति। सर्वेषामपि सर्वकारणम् इदं, सभी का ही सब कारण यही है। शीलम परमं भूषणम। शीलम एव, शीलम इत्युक्ते अस्माकं यः यत् शीलम् अस्ति, यः गुणः अस्ति तदेव अस्माकं परमं भूषणम्। ऐश्वर्यस्य भूषणं सुजनता। अस्माकं सुजनता यदस्ति, अस्माकं हमारे जो सुजन है, वही हमारा ऐश्वर्य है। ऐश्वर्य है, शौर्य है, अलंकार है। हमारा अलंकार क्या है? सुजनता ही हमारा अलंकार है। शौर्यस्य वाक् संयमो। हमारे जो हम लोग जो बोलते हैं और उसका जो वो जो वाक है, यदि हम उसको कंट्रोल कर सकते हैं, कहीं पर कुछ भी हम लोग बोलेंगे तो वो कंट्रोल करना नहीं है, है ना, संयम करना नहीं है। तो हम लोग अपने आप को कुछ कहते समय कभी क्रोधित होके भी हम लोग कुछ भी बोलते हैं, तो क्रोधित ना होते हुए हम लोग अपना वाणी को अगर यदि कंट्रोल कर सकते हैं तो वही हमारा अलंकार है। ज्ञानस्य पशमः श्रुतस्य। ज्ञान ही हमारा अलंकार है। श्रुतस्य कान का अलंकार या फिर सुनने का अलंकार, है ना। तो हमारा अलंकार क्या है? ज्ञान है। विनय वित्तस्य पात्रे व्ययः। सज्जन को धन देना, मतलब सज्जन को पास ही वित्तस्य व्ययः, धन सज्जन को ही देना, है ना। आक्रोधस तापसः। आक्रोध ही तापस का अलंकार है। क्षमा ही राजा का अलंकार है। ये सब कुछ जो है, ये सब कुछ का कारण है शीलम परमम भूषणम। जो हमारा शील है, हमारा गुण है, वही हमारे लिए परम भूषण
है, ऐसा इस सुभाषित में कहा गया है ना। तो ये सुभाषित जो है ये शार्दूल अस्ति खलु कि अत्र शार्दूल विक्रीडितं छंद में है शायद। हाँ, ऐश्वर्यस्य विभूषणं सुजनतां ऐश्वर्यस्य वाक्संयमो। हाँ, शार्दूल विक्रीडितमेव अस्ति। हाँ, सत्यं शार्दूल विक्रीडितं यत् अस्माकं छन्दः अस्ति, तस्मिन्नेव छन्दसि एतत् सुभाषितम् अस्ति। स्पष्टमस्ति वा अत्र अस्मिन् सुभाषिते किम् उक्तं तत् स्पष्टं वा? हरि ओम्। आं भ्राता स्पष्टमस्ति खलु? स्पष्टमस्मि। हाँ, अग्रे सुजन अच्छा एतत् एतदेव अस्ति। पदविभागः अत्र अस्ति, सन्धिः अत्र अस्ति। एतदपि अत्र एकः श्लोकः अस्ति। दिनयामिन्यौ सायं प्रातः शिशिरवसन्तौ पुनरायातः कालः क्रीडति गच्छत्यायुः तदपि न मुञ्चत्या शावायुः। एक क्षण। तो अस्य पदविभागं कुर्मः। अत्र अधः अस्ति दिनयामिन्यौ सायं प्रातः शिशिरवसन्तौ पुनः आयातः कालः क्रीडति गच्छति आयुः तद अपि न मुञ्चति मुञ्चत्याशावायुः। संधिः एवम् अस्ति, पुनः प्लस आयातः अत्र विसर्ग संधि भवति, गच्छति प्लस आयुः यण संधि, मुञ्चति अपि यण संधि, मुञ्चति प्लस आशावायुः यण संधि। अस्य अर्थः अस्ति दिन और रात्रि, सकाल और सन्ध्या, शीत वसंत ऋतु बार बार আসে আর যায়, সময় খেলা করে, आयु কমতে থাকে, তথাপি দুরাশা আমাদের কাছে আমাদের ছাড়ে না। अस्माकं या आशा वर्तते, या कामना वर्तते, सा कामना अस्माकं या इच्छा अस्ति कदापि इच्छायाः पूर्तता न भवति। इच्छायाः पूर्तता कदापि अस्मान् त्यक्त्वा न गच्छति। दिनम् आगच्छति, रात्रि आगच्छति, प्रातः सायं शीतकालः वसन्तकालः अपि आगच्छति, सर्वं गच्छति, समयः क्रीडति, परन्तु अस्माकम् आयुः अपि न्यूनं भवति, परन्तु अस्माकं दूराशा कदापि न्यूना न भवति। अस्य अर्थः एवमस्ति। दिनयामिन्यौ सायं प्रातः शिशिरवसन्तो पुनरायातः कालः क्रीडति गच्छत्यायुः तदपि न मुञ्चत्याशावयुः। एवमस्ति। किरातार्जुनीयस्य काचित् कथा अस्ति। अत्र अहम् एकवारम् इमां कथां पठामि। शिवः एकं वनेचरः प्रेषितवान्। स आगत्य अर्जुनं निवेदितवान्, भवान् राजश्रेष्ठः इति ममाभिप्रायः, अतः प्रार्थनां करोमि, अस्य वराहस्य शरीरे बाणो लग्नः, स्वस्माकम् अधिपस्य बाणः, भवान् महापुरुषः, भवता शिवबाणस्य अपहरणं न कर्तव्यम् इति। अर्जुनः उक्तवान्,
शिवस्य बाणः कुत्रापि लीनः स्यात्, अयं ममैव बाणः, शूरस्य मम अन्येषां बाणस्यापेक्षा नास्ति, किंच युगपत् बाणः प्रयुक्तः, अयं शिवस्यैव बाणः इति वक्तुं न युक्तिः। अहं वनवासी, वराहं हन्तुं मम अधिकारस्यैव इति। वनेचरो निवृत्तः, सः शिवं सर्वम् उक्तवान्। किरातरूपः शिवः प्रथमगणं प्रेषितवान्। प्रथमगणः अर्जुनेन सह युद्धम् अकरोत्, किन्तु पराजितः। अनन्तरं शिवस्य सुतः कार्तिकेयः युद्ध्या आगतवान्। अर्जुनस्तम् अपि पराजितवान्। ततः स्वयं शिव एव युद्धार्थं प्रस्थितः। किरातार्जुनीयोर्मध्ये भीकरं युद्धं प्रवृत्तम्। युद्धं दृष्ट्वा देवाश्चकिताः। किरातोऽतीव युद्धकुशलः। अतस्तं किमस्ति अत्र दृष्ट्वार्जुनस्तर्कितवान्। किरातोऽयं रथसैन्यहीनः, तथापि मम सामर्थ्यं कुण्ठितं करोति। अतोऽयं न किरातः दिव्यास्त्रैरस्य पराक्रमो निवारणीयः इति। ततो अर्जुनः प्रस्वापनं नामास्वरं विमुक्तवान्। अनेन महादेवः कुपितः। तदा तस्य तृतीयनेत्रज्वलोत्पन्ना। किमस्ति अत्र प्रस्वापनास्त्रम्। प्रस्वापनास्त्रं विफलञ्जकार। अर्जुनः नागास्त्रं विमुक्तवान्, तदपि विफलम् अभवत्। अतः किरातार्जुनीयोर्बाहुर्युद्धम् एवारब्धम्। भीकरं बाहुयुद्धे महान् ध्वनिरुत्पन्नः। उभयोरपि शरीरं रक्तमयं जातम्। युद्धे शिवः उपरि उद्गतवान्, किन्तु अर्जुनस्य पादं गृहीतवान्। इदं दृष्ट्वा शिवः बहु सन्तुष्टः। शिवः किरातवेषं परित्यज्य निजरूपमेव स्वीकृतवान्। अर्जुनः शिवं नमस्कृतवान्। शिव अपि अर्जुनम् आलिङ्गितवान्। तदा दिव्यध्वनिरुत्पन्नः। पुष्पवृष्टिश्च अभवत्। वयं किरातार्जुनीयस्य कथां जानीमः खलु। किरात् यदस्ति, अर्जुनः यदा वने आसीत् तदा शिवः किरात् इति रूपेण अर्जुनेन सह युद्धं कर्तुम् आगतवान्। इयमेव घटना, इयमेव कथा किरातार्जुनीयम् इति तस्य किरातार्जुनीयम् इति ग्रन्थे इयमेव कथा अस्ति, शिवस्य अर्जुनस्य च। तो शिवः किरात् रूपेण यदा आगतवान् अस्ति अर्जुनेन सह युद्धं कर्तुं, प्रथमं तु शिवः वनेचरं प्रेषितवान्। पुनः प्रथमं गणं, द्वितीयगणं, पुनः स्वपुत्रमपि कार्तिकेयमपि प्रेषितवान्। युद्धे पराजितः
हा, पुनः अन्ततो गत्वा शिवः स्वयम् आगतवान् अर्जुनेन सह युद्धं कर्तुं, परन्तु सः किरात् इति रूपं स्वीकृत्य आगतवान्, हा, अर्जुनेन सह युद्धं कर्तुम्। आदौ तु अस्त्रेण युद्धम् आसीत्, बाणेन, हा, पुनः बाणेन अपि न अभवत् युद्धं, हा, कोऽपि पराजयः न अभवत्। अनन्तरम् अन्ततो गत्वा हस्तेन एव युद्धम् आरब्धम् आसीत्, हा, हस्तेन एव युद्धम् आरब्धम् आसीत्। तदानीं बाहुयुद्धं यदस्ति, बाहुयुद्धम् आरब्धम् आसीत्। तदानीं बाहुयुद्धं यदा आरब्धं तदानीं किम् अभवत्, शिवः सन्तुष्टः जातः। कथं? तावत् महती शक्तिः अर्जुने आसीत्। अर्जुनः शिवम् उपरि उद्गतवान्, किन्तु अर्जुनस्य पादं तु गृहीतवान् शिवः, किमपि न अभवत्। अतः तत्सर्वं दृष्ट्वा शिवः पुनः स्वरूपं धृतवान्, स्वरूपे शिवस्य रूपं सः धृतवान्। पुनः अर्जुनः शिवं नमस्कृतवान्, शिवः अपि अर्जुनम् आलिङ्गितवान्। इत्येव इयमेव कथा अस्ति किरातार्जुनीयस्य। किरातार्जुनीयं यदस्ति, एषा अत्यन्तं प्रसिद्धा एका कथा अस्ति। इत्युक्ते यः ग्रन्थः अस्ति अत्यन्तम् अयं तु अत्यन्तं प्रसिद्धः ग्रन्थः किरातार्जुनीयं यदस्ति खलु अस्माकं। किरातार्जुनीयं वयं यदि पठामः तत्र श्लोकाः याः सन्ति खलु अस्माकं किरातार्जुनीयं, तत्र तु प्रायः सहस्राधिकाः श्लोकाः सन्ति किरातार्जुनीये। बहवः सर्गाः सन्ति। एतत्तु महाकाव्यम् अस्ति, क्षन्तव्यं, महाकाव्यम् अस्ति। किरातार्जुनीयं तु महाकाव्यम् अस्ति। अस्य कविः अस्ति, भवन्तः जानन्ति वा किरातार्जुनीयम् अस्य कस्य रचना अस्ति, कविः कः? भारविः। भारविः एव किरातार्जुनीयं तस्य कथा इति अस्ति। इत्युक्ते भारवेः एव महाकाव्यम् अस्ति, किरातार्जुनीयम् इति महाकाव्यम् अस्ति। एवमस्ति। इतोपि विषयाः सन्ति बहवः। एतावत् पर्यन्तं स्पष्टमस्ति खलु भवतां? कथा स्पष्टा अस्ति? हरि ओम्। हरि ओम्। हा, तो अद्य तु समयः अपि अधिकः जातः। अग्रे कदाचित् अन्तिमविषयं भवन्तः स्वयमपि पठन्ति चेदपि अत्र स्पष्टतया लिखितमेव अस्ति, स्वयं पठन्ति चेदपि ज्ञायन्ते। सामान्येव विषयाः अत्र सन्ति। एतावत् पर्यन्तमेव अद्य भवतु, यतोहि समयः सञ्जातः, अपरा अपि एका कक्षा अस्ति। अद्य एतावत् एव भवतु इत्येव मानसी भगिनी अग्रे भवति। धन्यवादः महोदय। इदानीं वयं शान्तिमन्त्रेण समापयामः। खमन्व्रता शान्तिमन्त्रस्य उच्चारणं करोतु कृपया। शांति मंत्र। ओम सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शांतिः। शुभरात्रिः। शुभरात्रि महोदय। शुभरात्रि महोदय।